प्रिय भक्तों नमस्कार। नवरात्रि के तीसरे दिन माँ चंद्रघंटा की पूजा की जाती है। माँ चंद्रघंटा देवी पार्वती का ही रूप है। भगवान शिव से विवाह के बाद देवी महागौरी ने अपने माथे को आधा चंद्र से सजाना शुरू कर दिया, जिसके कारण देवी पार्वती को देवी चंद्रघंटा के नाम से जाना जाने लगा। नवरात्रि के तीसरे दिन जो कोई भक्त माँ चंद्रघंटा की पूजा अर्चना करता है, उसके समस्त मनोकामनाएं पूर्ण होती हैं। इस वीडियो के माध्यम से हम आपको माँ चंद्रघंटा के मंत्र, प्रार्थना, स्तुति, ध्यान, स्तोत्र और कवच का पाठ बता रहे हैं। श्रद्धा भाव से श्रवण करें। ओम देवी चंद्रघंटायै नमः। पिंडज प्रवरारूढ़ा चंडकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चंद्रघंटेति विश्रुता। या देवी सर्वभूतेषु मा चंद्रघंटारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ध्यानं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढ़ा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गात्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपरां अणिमादिसिद्धिदात्री चंद्रघंटे प्रणमाम्यहं। चंद्रमुखी इष्टदात्री इष्टं मंत्रस्वरूपिणी धनदात्री आनंददात्री चंद्रघंटे प्रणमाम्यहं। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चंद्रघंटे प्रणमाम्यहं। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचंद्रघंटास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादि नास्ति श्रद्धामात्रेण सिद्धिदां। कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढ़ा चंद्रघंटा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गात्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपरां अणिमादिसिद्धिदात्री चंद्रघंटे प्रणमाम्यहं। चंद्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं। धनदात्री आनंददात्री चंद्रघंटे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चंद्रघंटे प्रणमाम्यहम्। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचंद्रघंटास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादिनास्ति श्रद्धामात्रेण सिद्धिदां। कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गात्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपरां अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणी धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादिनास्ति श्रद्धामात्रेण सिद्धिदां। कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गात्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपरां अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणी धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नाना रूप धारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चंद्रघंटे प्रणमाम्यहम्। रहस्यं शृणु वक्ष्यामि शैवेशे कमलानने श्रीचंद्रघंटास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादिनास्ति श्रद्धामात्रेण सिद्धिदां। कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गात्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपरां अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणी धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। रहस्यं शृणु वक्ष्यामि शैवेशे कमलानने श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादिनास्ति श्रद्धामात्रेण सिद्धिदां। कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गात्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपरां अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणी धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चंद्रघंटे प्रणमाम्यहं रहस्यं शृणु वक्ष्यामि शैवेशे कमलानने। श्रीचंद्रघंटास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादि नास्ति श्रद्धामात्रेण सिद्धिदां। कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गात्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपरां अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणी धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहं। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहं। रहस्यं शृणु वक्ष्यामि शैवेशे कमलानने। श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादि नास्ति श्रद्धामात्रेण सिद्धिदां। कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गात्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपरां अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणी धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहं। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहं। रहस्यं शृणु वक्ष्यामि शैवेशे कमलानने। श्री चंद्रघंटास्य कवचम सर्वसिद्धिदायकम बिना न्यासं बिना विनियोगम बिना शापोद्धा बिना होमम स्नानं शौचादि नास्ति श्रद्धामात्रेण सिद्धिदां कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढ़ा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गा त्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपरां अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणी धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहं। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहं। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादि नास्ति श्रद्धामात्रेण सिद्धिदां कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढ़ा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गा त्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपरां अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणी धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहं। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहं। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं। बिना शापोद्धा बिना होमं स्नानं शौचादि नास्ति श्रद्धा मात्रेण सिद्धिदां कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गात्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपरां अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणी धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहं। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहं। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादि नास्ति श्रद्धा मात्रेण सिद्धिदां कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गात्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपरां अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणी धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहं। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहं। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादि नास्ति श्रद्धा मात्रेण सिद्धिदां। कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गा त्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपरां अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणी धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहं। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहं। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादि नास्ति श्रद्धामात्रेण सिद्धिदां। कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गा त्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपरां अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणी धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहं। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहं। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादि नास्ति श्रद्धामात्रेण सिद्धिदां। कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गा त्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपरां अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणी धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहं। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहं। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादि श्रद्धामात्रेण सिद्धिदां। कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गा त्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपरां अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणी धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहं। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहं। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादि श्रद्धामात्रेण सिद्धिदां। कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां। सिंहारूढ़ा चंद्रघंटा यशस्विनी मणिपुरस्थितां तृतीय दुर्गा त्रिनेत्रां खड्ग गदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बर परिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपराम् अणिमादिसिद्धिदात्री चंद्रघंटे प्रणमाम्यहं। चंद्रमुखी इष्टदात्री इष्टं मंत्रस्वरूपिणी धनदात्री आनंददात्री चंद्रघंटे प्रणमाम्यहं। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चंद्रघंटे प्रणमाम्यहं। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचंद्रघंटास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादिनास्ति श्रद्धामात्रेण सिद्धिदां। कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढ़ा चंद्रघंटा यशस्विनीं मणिपुरस्थितां तृतीय दुर्गा त्रिनेत्रां खड्ग गदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बर परिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपराम् अणिमादिसिद्धिदात्री चंद्रघंटे प्रणमाम्यहं। चंद्रमुखी इष्टदात्री इष्टं मंत्रस्वरूपिणी धनदात्री आनंददात्री चंद्रघंटे प्रणमाम्यहं। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चंद्रघंटे प्रणमाम्यहं। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचंद्रघंटास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादिनास्ति श्रद्धामात्रेण सिद्धिदां। कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढ़ा चंद्रघंटा यशस्विनीं मणिपुरस्थितां तृतीय दुर्गा त्रिनेत्रां। खड्ग गदा त्रिशूल चाप शर पद्म कमंडलु माला वराभीत कराम पटांबर परिधानां मृदुहास्या नानालंकार भूषितां मंजीरहार केयूर किंकिणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपराम् अणिमादि सिद्धिदात्री चंद्रघंटे प्रणमाम्यहं। चंद्रमुखी इष्टदात्री इष्टं मंत्रस्वरूपिणी धनदात्री आनंददात्री चंद्रघंटे प्रणमाम्यहं। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चंद्रघंटे प्रणमाम्यहं। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचंद्रघंटास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादिनास्ति श्रद्धामात्रेण सिद्धिदां। कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गात्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपराम् अणिमादि सिद्धिदात्री चंद्रघंटे प्रणमाम्यहं। चंद्रमुखी इष्टदात्री इष्टं मंत्रस्वरूपिणी धनदात्री आनंददात्री चंद्रघंटे प्रणमाम्यहं। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चंद्रघंटे प्रणमाम्यहं। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचंद्रघंटास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादिनास्ति श्रद्धामात्रेण सिद्धिदां। कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गात्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां। मृदुहास्या नानालंकार भूषिता मंजीरहार केयूर किंकिणी रत्न कुंडल मंडितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपरां अणिमादिसिद्धिदात्री चंद्रघंटे प्रणमाम्यहं। चंद्रमुखी इष्टदात्री इष्टं मंत्रस्वरूपिणी धनदात्री आनंददात्री चंद्रघंटे प्रणमाम्यहं। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चंद्रघंटे प्रणमाम्यहं। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचंद्रघंटास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादि नास्ति श्रद्धामात्रेण सिद्धिदां। कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गात्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपरां अणिमादिसिद्धिदात्री चंद्रघंटे प्रणमाम्यहं। चंद्रमुखी इष्टदात्री इष्टं मंत्रस्वरूपिणी धनदात्री आनंददात्री चंद्रघंटे प्रणमाम्यहं। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चंद्रघंटे प्रणमाम्यहं। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचंद्रघंटास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादि नास्ति श्रद्धामात्रेण सिद्धिदां। कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गात्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहार केयूर किङ्किणी रत्न कुंडल मंडितां प्रफुल्ल वंदनां विवाधारां कांतकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपरां अणिमादिसिद्धिदात्री चंद्रघंटे प्रणमाम्यहं। चंद्रमुखी इष्टदात्री इष्टं मंत्रस्वरूपिणी धनदात्री आनंददात्री चंद्रघंटे प्रणमाम्यहं। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चंद्रघंटे प्रणमाम्यहं। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचंद्रघंटास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादिनास्ति श्रद्धामात्रेण सिद्धिदां। कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गात्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटिनितम्बनीं आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपरां अणिमादिसिद्धिदात्री चंद्रघंटे प्रणमाम्यहं। चंद्रमुखी इष्टदात्री इष्टं मंत्रस्वरूपिणी धनदात्री आनंददात्री चंद्रघंटे प्रणमाम्यहं। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चंद्रघंटे प्रणमाम्यहं। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचंद्रघंटास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादिनास्ति श्रद्धामात्रेण सिद्धिदां। कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढा चन्द्रघण्टा यशस्विनीं मणिपुरस्थितां तृतीयदुर्गात्रिनेत्रां खड्गगदा त्रिशूलचापशर पद्मकमण्डलुमाला वराभीतकरां पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां विवाधारां कान्तकपोलां तुगं कुचां। कमनीयां लावण्यां क्षीणकटिनितम्बनीम् आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणी धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। रहस्यं शृणु वक्ष्यामि शैवेशी कमलानने श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकं बिना न्यासं बिना विनियोगं बिना शापोद्धा बिना होमं स्नानं शौचादिनास्ति श्रद्धामात्रेण सिद्धिदां। कुशिस्यां कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचित्।